श्रीकृष्णचारित्रमञ्जरी विष्णुब्रह्मादिदेवैः क्षितिपरहरणे प्रार्थितः प्रादुरासीद् देवक्यां नन्दनन्दी शिशुवधविहितां पूतनां यो जघान उत्थान उत्सुक्यकाले रथचरणगतं चासुरं पादघातैः चक्रावर्तं च मात्रा गुरुरिति निहितो भूतले सोऽवतान्मान् यो मातुर्जृम्भमाणो जगदिदमखिलं दर्शयन्नङ्करूढो गर्गेण चीर्णनामा कृतरुचिरमहाबाललीलो वैश्यैः गोपीगेहेषु भाण्डस्थितमुरुदयया क्षीरदध्यादिमुष्णन् मृन्ना भक्षीति मातुः स्ववदनगजद्भासयन् भासतां मे दद्नो मत्रस्य भङ्गादुपगमितरुषा नन्दपत्न्यातबद्धः कृच्छ्रेणुलूखले यो धनपतितनयो मोचयामास शापात् नन्दाद्यैः प्राप्य वृन्दावनमिह रमयन् वेणुनादादिभिर्यो वत्सान् पान्वत्सरूपं क्रतुभगरिमतो पोतयन्सोऽवतान्माम् रक्षन् वत्सान्वयस्यैर्भकमभिनदतो तिग्मतुण्डे गृहीत्वा प्रीतिं कर्तुं सखीनां करमपि बलतो घातयन् कालियाहिम् उन्मत्योद्वाश्य कृष्णामतिविमलजलां यो व्यधाद्यावह्निं सुप्तानावृत्य गोष्ठे स्थितमपि वदसौ दुष्टवृक्षच्च दव्यात् दुर्गारण्यप्रवेशाच्युत निजसरणिन् गोगणानाह्वयद्वो दावाग्निं तत्र पीत्वा समपुषदनुगान् गोपकानाविषिन्नान् गोभिर्गोपैः परितः सरिदुदकतटस्थोपले भोज्यमन्नं भुक्त्वा वेणोर्निदाद्व्रज गतवनिता चित्तहारी स माव्यात् कृष्णोऽस्माकं पतिः शादिति कृततपसां मज्जने गोपिकानां नग्नानां वस्त्रदाता द्विजवरवनितानीतमन्नं समस्नन् श्रान्तैर्गोपैः समं यो बलमतनबलावाहृतेऽस्मिन् सौवृष्टौ प्रोद्धृत्याहार्यवर्यं निजजनमखिलं पालयन् पात्वसौ मां गोविन्दाख्योततातं जलपतिहृतमानीय लोकं स्वकीयं यः कालिन्द्यानि छायामरमयदमलज्योत्स्नया दीपितायां नन्दादीनां प्रतश्रय व्रजगतवनितागानकृष्टार्थचित्ताः चार्वङ्गीर्नर्मवाक्यैः स्तनभरनमिताः प्रीणयन् प्रीयतां नः अन्तर्दत्ते स्म तासां मदहरणकृते त्वेकया क्रीडमानः स्वस्कन्धारोहणाद्यैः पुनरपि विहितो गर्वशान्त्यै मृगाक्षाः खिन्नानां गोपिकानां बहुविधनुतिर्भीर्यो वहन् प्रीतिमाविः प्राप्तो रासोत्सवेन निरमयदबलाः प्रीयतां मे हरिः सह हत्वायः शङ्खचूडं मणिमतसमदादग्रजायार्थ गोपीगीतानेकस्वलीलो हतवृषभमहापूर्वदेवोमरेड्यः केशिप्राणापहारी सुरमुनिवदनप्रार्थिता शेषकृत्तो हत्वा पुत्रं मयश्च स्वजनमपि हितं मोचयन् मोक्षदः स्यात् अक्रूराकारितो यान् व्रजयुवती जनान् सां त्वयित्वा भितप्तान् स्वं रूपं मज्जतेऽस्मै विलसितमहिगं दर्शयंस्तेन वन्द्यः यो गत्वा कंसधानीं वृतरजकशिराश्चारुवेशः सुधाम्नः प्रीतिं कुर्वंस्त्रीवक्रां व्यतनुतरुचिरां पौरमह्यो पतात्सः शार्वं भङ्क्त्वा धनुर्यो बलमपि धनुषो रक्षकं कुञ्जरं तं मल्लांश्चाणूरपूर्वानपि सह सहजो मर्दयन् सुतङ्गमञ्चात् भोजेशं पातयित्वा यशोमकृतनिजान् नन्दयन् प्राप्य गर्गात्
द्वैजं संस्कारमाप्तो गुरुमत विदिताशेषविद्योपतान्नः दत्त्वा पुत्रं प्रवक्त्रे प्रतिगतमधुरः सान्त्वयन्नुद्धवासाद्गोष्ठस्थान् नन्दपूर्वा नरमयधवलां प्रीतिकृद्यः शुभश्च अक्रूरश्चाततेन प्रतिविदितपृथा पुत्रकृतो जरायाः सूनुः निर्भिन्नसेनं व्यतनुत बहुशो विद्रुतं नः सह पायात् पुर्या निर्गत्य रामादत सह मुसली प्राप्य कृष्णोऽभ्यनुज्ञां गोमन्तं चापि मौलिं खगपतिविहितां वासुदेवं शृगालं हत्वा शत्रुं च पुर्यामतिजलधि पुरीं निर्मितां बन्धुवर्गान् नित्येयः सोवतान्नः प्रमथितयवनो मौचुकुन्दाक्षिवाह्नेः राज्ञा संस्तूयमानो हतयवनबलो भीतवन्मागदेशात् गोमन्तं प्राप्य भूयो चितमगधपतिर्जातशान्ताग्निशैलः आगत्य द्वारकां यो हृदिकसुतगिरा ज्ञातकौन्तेयकृत्यः पश्यत्स्वादाय भीष्मीं नृषु युधि चितवान् बुभृतः प्रीयतां नः वैरूप्यं रुग्मिणो योकृत मणिसहितं जाम्बवद्देहजातां सत्यां तेनैव युक्तामपि परिजगृहे हस्तिनं कुल्यहेतोः यातो यशात्र सत्या शुचमत समगाद्वारकां सत्ययेतो द्रष्टुं पार्थान् स कृष्णां द्रुपदपु रमगाद्विद्लक्षान् स पायात् कृष्णः प्राप्याथ सत्राजितहितवदकृद्यः शिवपल्कस्य सूनौ रत्नं सन्दश्र रामं विदितगतरूषं द्रष्टुकामः प्रतस्ते इन्द्रप्रस्थस्थ पार्थानथ स विजयो यामुनं तीरमायन् कालिन्दीं तत्र लब्ध्वा यमसुतपुरकृत् पातु मां द्वारकास्थः यो जह्ने मित्रविन्दामत दृढवृषभान् सप्तबद्ध्वापि नीलां भद्रां मद्रेश पुत्रीमपि परिजगृहे शक्रविज्ञापितार्थः तार्क्ष्यारूढः सभार्यो हिमगिरिशिखरे भौमदुर्गं समेत्य छित्त्वा दुर्गाणि कृत्वा मुरगलमरिणा देवतेभ्यः स माव्यात् त्रिंशत्पञ्चावधीद्य सचिववरसुतान् भूमिजेनातिघोरं युद्धं कृत्वा गजाद्दैरिहृतशिरसं तं व्यदाद्भूस्तुतोऽथ कृत्वा राज्यैश्य सूनुं वर युवतिजनान् पूरिशश्चारुवेशान् प्राप्यय्य द्वारकां सोकृत मुदमुदितो कुण्डलाभ्यामवेन्माम् इन्द्राराध्यो मरेन्द्रप्रिय तममगमाहृत्य देवान् विजित्य प्राप्याथ द्वारकां यः सुतमतिरुचिरं रुक्मिणीशः प्रपेदे भ्रातृव्यं पौण्ड्रकाख्यं पुररुदमतनोत् कृत्तशीर्षं तदीया पत्योत्पन्नां च कृत्यां रथचरणरुचा कालयन् कामदुःशात् कृष्णः शूरोपरागे निजयवति गणैर्भार्गवं क्षेत्रमाप्तस्तत्र यातान् स्वबन्धून् मुनिगणमपि सन्तोष्ययज्ञं स्वपित्रा येनुष्ठाप्याप्यनैजं पुरमतवदितानेकतत्त्वानि पित्रे मातुः पुत्रान् प्रदर्शाकृत हितमहितं मेपनुद्यात् स ईशः रुक्मिण्या नर्मवाक्यैरमत बहुभिः स्त्रीजनैर्योतपुत्रानेकैकशां प्रपेदे दश रुचिरान् पौत्रकानप्यनेकान् पौत्रशोद्वाहकाले वृषकुपितबलाद्रुग्मीणं घातयित्वानन्दन् योषिद्गणेन प्रतिगृहमबला प्रीतिकारी गतिर्मे नानारत्नप्रदीप्ता समविभवयुतद्विष्टसाहस्रकान्ता गेहेष्वस्नन् शयानः क्व च जपम
गृहादीनि कुर्वन् क्वचिच्च दिव्यन्नक्षैर्ब्रूवाणः प्रवचनमपरैर्मन्त्र यन्नेवमादि व्यापारान्नर दश प्रतिशतमहो दर्शयन्नः स पायात् प्रातध्यायन् प्रसन्नः कृतनिजविहितः सत्सभां प्राप्य कृष्णो दूतं राज्ञां प्रतोष्यामर मुनिविदिताशेषकृत्यः प्रयासीत चक्रप्रस्थं चमूभिर्बहु विभवयुतं बन्धुभिर्मानितोऽयं प्रेमेनापात्य बार्हाद्रतामत नृपतीन् मोचयन्मे प्रसीदेत् पुत्रं राजस्य कृत्वा हृतशिरसमतो चेदिराजं विधाय प्रोद्यन्तं राजसोऽयं यमसुतविहितं संस्थितं यो विधाय चक्रप्रस्थात् प्रयातो निजनगरमसौ साल्वभग्नं समीक्ष क्रुद्धो घन्नब्दिगं तं शिववरबलिनं यान्पुरं पातु नित्यं विप्रादाकण्ड्य धर्मं वनगतमनुजैः सान्त्वयित्यैत्य सर्वानभेत्य द्वारकां यो मृगमतकुजनीं दिव्यरूपं चकार गत्वा वैदेहगेहं कतिपयदिवसांस्तत्र नीत्वातिभक्तौ सन्तोष्यद्वारकां यान् बहुबलसमतो यन्नुपप्लाव्यमव्यात् दौत्यं कुर्वन्ननन्त निजरुचिरत नूर्दर्शयन् दिव्यदृष्टेर्गीता तत्त्वोपदेशाद्रणमुख विजयश्चाचरन् सारथित्वं नीत्वा कैलासमेनं पशुपतिमुखतो दापयित्वास्त्रमस्यै भीमेनापात्य दुष्टं क्षितिपतिमकरोद्धर्मराजं तमीडे प्राप्तः स्थानं यदूनां प्रियसकमकृता वाप्तकामं कुचेलं कुर्वन् कर्माश्वमेधं निजभवनमतो दर्शयित्वार्जुनाय पुत्रान् विप्राय दत्त्वा सहसहजमसौ दन्तवक्त्रं निपात्य प्राप्याथ द्वारकां स्वां समवतु विहरन्नुद्धवायोक्ततत्त्वः रक्षन् लोकान् समस्तान् निजजननयनानन्दकारी निरस्तावद्य सौख्यैक्यमूर्तिः सुरतरुकुसुमैः किर्यमाणो मरेन्द्रैः सिद्धैर्गन्धर्वपूर्वैर्जय जयवचनैः स्तूयमानोऽत्र कृष्णः स्त्रीभिः पुत्रैश्च पौत्रैः स जयति भगवान् सर्वसम्पत्समृद्धः इति श्रीकृष्णचारित्रमञ्जरी क्लेशतः कृत राघवेन्द्रेण यतिना भूयात् कृष्णप्रसाददा इति श्रीराघवेन्द्रतीर्थचरणविरचिता श्रीकृष्णचारित्रमञ्जरी भारतीरमण मुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु।